दशकम् 80 सत्राजितस्त्वमदलुब्धवदर्कलब्धं दिव्यं स्यमन्तकमणिं भगवन्नयाचीः तत्कारणं बहुविधं मम भाति नूनं तस्यात्मजां त्वयिरतां चलतो विवोढुम् अदत्तं तं तुभ्यं मणिवरमनेनाल्पमनसा प्रसेनस्तद्भ्राता गलभुवि वहन् प्राप मृगयाम् अहन्नेनं सिंहो मणिमहसि मांसभ्रमवशात् कपीन्द्रस्तं हत्वा मणिमपि च बालाय ददिवान् शशंसुः सत्राजिद्गिरिमनुजनास्त्वां मणिहरं जनानां पीयूषं भवते गुणिनां दोषकणिका ततः सर्वज्ञोऽपि स्वजनसहितो मार्गणपरः प्रसेनन्तं दृष्ट्वा हरिमपि गतोऽभूत् कपिगुहां भवन्तमवितर्कयन्नतिवया स्वयं जाम्बवान् मुकुन्दशरणं हि मां कैकरोतुमित्यालपन् विभो रघुपते हरे जय जयेत्यलं मुष्टिभिः चिरं तव समर्चनं व्यदितभक्तचूडामणिः बुद्ध्वा दतेन दत्तां नवरमणिं वरमणिं च परिगृह्णन् अनुगृह्णन् अमुमागाः सपदि च सत्राजिते मणिं प्रादाः तदनु स खलु व्रीडा लोलो विलोल विलोचनां दुहितरमहो धीमान् भावां गिरैव परार्पिताम् अदितमणिना तुभ्यं लभ्यं समेत्य भवानपि प्रमुदितमनास्तस्यैवादान् मणिं गहनाशयः व्रीडाकुलां रमयते त्वयि सत्यभामां कौन्तेयदाह कथयात कुरुन् प्रयाते हि गान्धिनेय कृतवर्म गिरा निपात्य सत्राजितं शततनोर्मणिमाजहार शोकात् कुरूनुपगतामवलोक्य कान्तां हत्वा धृतं शततनुं समहर्षयस्ताम् रत्ने सशङ्क इव मैथिलगेहमेत्य रामो गदां समशिशिक्षितदार्तराष्ट्रम् अक्रूरयेष भगवन् भवदिच्छयैव सत्राजितः कुचिरितस्य युयोज हिंसाम् अक्रूरतो मणिमणा कृतवान् पुनस्त्वं तस्यैव भूतिमुपधातुमिति ब्रुवन्ते भक्तस्त्वयि स्थिरतरः स हि गान्धिनेयः तस्यैव कापदमते कथमीश जाता विज्ञानवान् प्रशमवान् इत्युदीर्णं गर्वं ध्रुवं शमयितुं भवता कृतैव यातं भयेन गतवर्मयुतं पुनस्तमाहूय तद्विनिहितं च मणिं प्रकाश्य तत्रैव सुव्रतधरे विनिधाय तुष्यन् भामा कुचान्तरशय पवनेशपायाः सर्वत्र गोविन्दनाम संकीर्तनं गोविन्दा गोविन्द।